इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना अभ्यर्थिताः यत् सर्वैः अस्मिन् अमृतकाले एकीभूय भारतराष्ट्रं विज्ञान प्रौद्योगिक्योः वैश्विक केन्द्रं रचयेयुः इति। विदेशमन्त्रिणा एस जयशंकरेण भारत जीसीसी इत्येतयोः मध्ये परामर्शतन्त्रस्य एकस्मिन् सहभागिता ज्ञापने हस्ताक्षरं कृतम्। अपि च एशिया क्रिकेट चषक प्रतिस्पर्धायां श्रीलंका पाकिस्तान दलयोर्मध्ये अन्तिमा चषकीय स्पर्धा अद्य भविष्यति। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधं अवश्यमेव स्वीकुर्वन्तु, अनवधानतां च नैव आचरन्तु। सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु। दैहिकदूरतां पालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। यतोहि औषधमपि समवधानतापि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना राज्यानि केन्द्रशासित प्रदेशाश्च अभ्यर्थिताः यत् सर्वैः अस्मिन् अमृतकाले एकीभूय भारतराष्ट्रं विज्ञान प्रौद्योगिक्योः वैश्विक केन्द्रं रचयेयुः इति। सः ह्यः दृश्यश्रव्य माध्यमेन अहमदाबादस्य विज्ञाननगरे समायोजितस्य द्विदिवसीयस्य केन्द्र राज्य विज्ञान सम्मेलनस्य उद्घाटनानन्तरं सभां सम्बोधयन् आसीत्। श्रीमोदी राज्यानि प्रति उक्तवान् यत् तानि वैज्ञानिकेभ्यः आवश्यकीयया सहायतया दद्युः। सहैव हि विज्ञान प्रौद्योगिकी संस्थानां निर्माणे अपि बलं दद्युः। तेनोक्तं यत् राज्यानां उच्चशिक्षा संस्थानेषु अपि नवाचाराय प्रयोगशालाः वरिवर्धनीयाः। प्रधानमन्त्रिणा उक्तं यत् केन्द्रप्रशासनं विज्ञानाधारित विकास दिशि कार्यरतम् अस्ति। तेनोक्तं यत् चतुर्दशोत्तर द्विसहस्रतम वर्षानन्तरं क्षेत्रेऽस्मिन् प्राचुर्येण विनिवेशो विधीयते। उक्तं यत् जनसामान्यानां समस्यायाः निराकरणाय विज्ञान प्रौद्योगिकी सम्बद्धानि अनुसन्धानानि स्थानीयस्तरान्तं यावत् नेतव्यानि। प्रधानमन्त्रिणा नरेन्द्रमोदिना सितम्बर मासस्य सप्तदश दिनांके व्याघ्र पुनर्वास परियोजनायाः शुभारम्भो विधास्यते। ह्यः ओडिशायाः राजधान्यां भुवनेश्वरे जन्तुशालायाः निदेशकाणां राष्ट्रिय सम्मेलने केन्द्रीय पर्यावरण वन जलवायु परिवर्तन मन्त्रिणा भूपेन्द्र यादवेन इयं वार्ता कथिता। तेनोक्तं यत् एतस्यै परियोजनायै नामीबियातः व्याघ्र पशवः भारते आगमिष्यन्ति। प्रधानमन्त्री नरेन्द्रमोदी श्वः प्रातः सार्धसप्तवादने ग्रेटर नोएडा स्थले आयोजयिष्यमाणस्य इण्डिया एक्सपो सेन्टर एण्ड मार्ट इण्टरनेशनल डेयरी फेडरेशन वर्ल्ड डेयरी समिट 2020 इत्यस्य सम्मेलनस्य उद्घाटनं करिष्यति। चतुः दिवसात्मकम् इदं सम्मेलनम् अस्य मासस्य पञ्चदश दिनांकं यावत् प्रचलिष्यति, यस्मिन् 50 देशानां प्रायशः 15% प्रतिभागिनः भागं ग्रहीष्यन्ति। विदेशमन्त्रिणा एस जयशंकरेण भारत जीसीसी इत्येतयोः मध्ये परामर्शतन्त्रे सामुद्रिक सहयोग परिषदः महासचिवेन नायेफ फलाद मुबारक अल हजरफ इत्यनेन सह एकस्मिन् सहभागिता ज्ञापने हस्ताक्षरं कृतम्। जयशंकरेण जीसीसी इत्यस्य महासचिवेन सार्धं द्वैपाक्षिकी वार्ता अपि समनुष्ठिता। एशिया चषक क्रिकेट प्रतिस्पर्धायां श्रीलंका पाकिस्तान दलयोर्मध्ये अन्तिमा चषकीय प्रतिस्पर्धा अद्य भविष्यति। प्रतिस्पर्धा इमाम् अद्य सायं दुबई अन्ताराष्ट्रिय क्रीडांगणे भारतीय समयानुसारं च सार्ध सप्तवादनतः आरप्स्यते इति वार्ताः।